ईश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीलक्ष्मी हयग्रीव पञ्चरत्नम् ज्ञानानन्दामलात्मा करिकलुषमहर्दूलवादूलनामा सीमाधीतात्मभूमा मम हयवदना देवता दावितारिः। याता श्वेताब्जमद्यम् प्रविमलकमलश्रग्धरा दुग्धराशिः स्मेरा सा राजराजप्रभृतिनुतिपदम् सम्पदम् संविधत्ता। धाराधारादिनाथस्फटिकमणिसुधा हीरहाराभिरामा रामारत्नाब्जिकन्या कुचलकुचपरीरम्भ संरम्भधन्या मान्यानन्यार्घदास्य प्रणतदधिपरित्राणसन्द्रात्वदीक्षा दक्षा साक्षात्कृतैषा सपति हयमुखी देवता सावधान्नः। अन्तर्द्वान्तस्य कल्यम् निगमहृतसुरध्वंसनैकान्तकल्यम् कल्याणानाम् गुणानाम् जलदिमभिनमद्बान्धवम् सैन्धवास्यम् शुभ्राम् शुभ्राजमानम् ददतमरितरौ पुस्तकम् हस्तकञ्जैः भद्राम् व्याख्यानमुद्रामभिहृतिशरणौ याम्युदारम् सदारम्। वन्दे तम् देवमाद्यम् नमदमनमहारत्नकोटीरकोटि बाटीनिर्यन्तनिर्यद्घृणिगणमसृणीभूतपादांशुजातम् श्रीमद् रामानुजार्य श्रुतिशिखर गुरु ब्रह्मतन्त्र स्वतन्त्रैः पूज्यम् राज्यम् सभाज्यम् कलिलिपु गुरुभिः सर्वदशवोत्तमाङ्गम् विद्याहृद्यानवद्याय धनककरुणा सारसार प्रसारात् तीराधाराधरायामजनिजनिमताम् तापनिर्वापयित्री श्रीकृष्ण ब्रह्मतन्त्रादिमपद कलिजित् संयमीन्द्रार्चितम् तत् श्रीमद्धामादिभूम प्रतयतु कुशलम् श्रीहयग्रीव नाम। हयग्रीव मन्त्रः ॐ अस्य श्री हयग्रीव महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्रीहयग्रीवः परमात्मा देवता हकारम् बीजम् यकारम् शक्तिः ग्रीवकीलकम् श्रीहयग्रीवप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् ज्ञानानन्दमयम् देवम् निर्मलस्फटिकाकृतिम् आधारम् सर्वविद्यानाम् हयग्रीवमुपास्महे। मूलमन्त्रः उद्गीतप्रणवोद्गीत सर्ववागीश्वरेश्वर सर्ववेदमयाचिन्त्य सर्वम् बोधय बोधय। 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 उद्गीतप्रणवोद्गीत सर्ववागीश्वरेश्वर सर्ववेदमयाचिन्त्य
sarvam bodhaya bodhaya udgita pranavodgita sarva vagishwareshwara sarva vedamaya chintya sarvam bodhaya bodhaya moola mantra japaha